So we have to now understand what are our maryadas, how we have to live within our maryadas. And I'm sure if you really work out your Sri Ganesha, for that the best is to meditate. Put yourself on some nice turf, grass, sit on that, put your left hand with the light and right hand on the mudra and say Atharvashirsha. If you can remember it by heart, it's a very good thing, otherwise you can keep the book and read it or say Ganesha's mantra to begin with. It's going to help you very much. It's going to help you, your eyes, it's going to your whole thing is going to be very nice. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खण्डितं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात् अवपुरस्तात् अवोत्तरात् अवदक्षिणातात् अवचोद्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं मान्मयस्त्वं चिन्मय त्वं आनन्दमयस्त्वं ब्रह्मय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं वस्त्रस्तुतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमा त्वं ब्रह्म भूभूर्वस्वरोम् कर्णादीन् पूर्वमुच्चार्य कर्णादीन् तदन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं कारिरविद्धम् एतत्तमनुस्वरूपं रकारो पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तरूपं बिन्दुरुत्तरूपम् नादसन्नानं सौहिता सन्धि वैशा गणेशविद्या गणकऋषि नित्ये गायत्री छन्दः ॐ नेताय नमः ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरहस्तं पाशमङ्कुशधारणम् रदं च वरदं हस्तैरभिराणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासुकं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं
பக்தானும் கம்பிலம் தேவம் ஜகத காரணம் அச்சுதம் ஆவே பூதம் சித் யாதவ் தேஹ புருஷாத் பரம் ஏவம் ஜாயதி யோ நித்யம் ஸ்ரீ யோகி யோகினாம் வரஹ नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः साक्षात् श्रीगणेश सहजी श्री निर्मला देवी नमो नमः।